उपत्या दशकम् अत्रे पुत्रतया पुरा त्वम् अनसूयां हि तत्ताभितो जातः शिष्यनिबन्तदन्त्रितमनस्त्वश्चरन् कान्तया दृष्टो भक्ततमेन हे पालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय दधित स्वेनैव चान्ते वदं सत्यं कर्तुमतार्जुनस्य च वरं तश्चक्तिमात्रानतं ब्रह्मत्वेषि तदा किलं नृपकुलं हन्तुञ्च भूमेर्बरम् सञ्चातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरज पित्रो रदा संमदं गणश्च दुर्दशवया गन्धर्वराजेवनाग् आसक्तां किल मातरं प्रतिपितु क्रोताकुलस्याज्ञया ज्ञादिकसोदरै सममिमा चित्वात् शान्तात् पितुस्तेषां जीवनयोगमा पितवरं माता च देदात् पित्रा मातृमुदे स्वता हृत पित्रा मातृमुदे स्तवा तेनो निजादाश्रमात् हिमगिरा भृकोर्गिराहिमगिरा भाराद्यगौरीपतीं लब्ध्वा तत्परशुं तद् तदनुज् चेदी महास्त्रादिकं प्राप्तो मित्रमता कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् सुरगवी सम्प्राप्तसम्बद्गनैस्त्वत्पित्रा परिपूजित पुरगतो दुर्मन्त्रिवाचा पुनः कां क्रेतुं सचिवं तेनापि रुन्दन्मुनी चक्रेण वत्सो हृतः शुक्रो जीविततातवाक्यचलितक्रोधोतसुसैक्यासमं बिभ्रद्यातमहोदरूपनिहितं चापं कुटारं शरान् आरुढस्सहः सह वाहयन्त्रिकरतं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्राप्स्तु ता सङ्ग्रहम् सम्प्राप्स्तु ता सङ्गरं पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्मः सेनानीभिरनेकमित्रनिवहैर् व्याजृम्बिदायोदनः सद्यस्तत्ककुटारबाणविदलन् निःशेषसैन्योत्करो भीतिप्रदृदनष्टशिष्टतनयस्त्वामापदेहयः लीलावारितनर्मदा जलवलङ्केशगर्वापः श्रीमद्पाहुसहस्रमुक्तबगुशस् रास्त्रं निरुन्धन्नमु चक्रे त्वय्यत वैष्णवेऽपि विपले भूत्वा हरिन् त्वामुदा ज्ञायन्तं चितसर्वदोषमवधिस् सोगात् परं ते पदं भूयो मशितकेकयात्मजगणैस्ताते हते रेणुकाम् आज्ञानं हृदयं निरीक्ष्य भगुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरदायुधस्त्वमकृता विप्रदृहक्षत्रियान् तिक्षक्रेषु कुटारयन् विशिकयन् निक्षत्रिया मेदिनी ताजो जीवनकृन्दृपालकुलं त्रिसप्तकृत्वो जयन् सन्तर्प्यातसमन्तपञ्चकमः गे पितॄन् यज्ञेक्ष्माम् अपि काश्यपादिषु दिशन् साल्वेन युध्यन् पुनः कृष्णोमुं निहनिष्यति दिशमितो युद्धात्कुमारैर्भवा यस्यास्त्राणि महेन्द्र भूप्रति तपस् तन्वन् पुनर्मज्जितां गोकर्णावधिसागरेण धरणीं दृष्ट्वातिसहस्तापसैः ध्यातेश्वासधृता न वासचकितं सिन्धुं उत्सार्योद्धृतकेरलो बृहपते